सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ एकोनषष्टितमोऽध्यायः। राजोवाच यथा हतो भगवता भौमो येन च तास्त्रियः निरुद्धायेतदा चक्ष्व विक्रमं शार्ङ्गधन्वनः। श्रीशुक उवाच इन्द्रेण हृतछत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्तानेन ज्ञापितो भौमचेष्टितं सभार्यो गरुडारूढः प्राग्ज्योतिषपुरं ययो गिरिदुर्गैः शस्त्रदुर्गैः जलाग्न्यनिलदुर्गमं मुरपाशायुतैर्घोरैः दृढैः सर्वतावृतं गदया निर्विभेदाद्रीन् शस्त्रदुर्गानि सायकैः चक्रेणाग्निं जलं वायुं मुरपाशांस्ततासिना शङ्खनादेन यन्त्राणि हृदयानि मनस्विनां प्राकारं गदया गुर्व्यां निर्बिभेदगदाधरः। पाञ्चजन्यध्वनिं श्रुत्वा युगान्ताशनिभीषणं मुरशयान उत्तस्थौ दैत्यः पञ्चशिराजलात् त्रिशूलम् उद्यम्य सुधुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्भनः ग्रसं स्त्रिलोकीम् इव पञ्चभिर्मुखैः अभ्यद्रवत्ताक्ष्यसुतं यतोरगः आविद्यशूलं तरसा गरुत्मते निरस्य वक्त्रैर्व्यनधत्स पञ्चभिः सरोदसी सर्वदिशोऽन्तरं महान् आपूरयन्नण्डकटाहमावृणोत् तदा पतद्वै त्रिशिकं गरुत्मते हरीशराभ्यामभिनत्रिदौजसा मुखेषु तं चापि शरैरताडयत् तस्मै गदां सोऽपि रुषा व्यमुञ्चत तामापतन्तीं गदया गदामृधे गदाग्रजो निर्बिभिदे सहस्रधा उद्यम्य बाहूनभिधावतोजितः शिरांसि चक्रेण जगारलीलया व्यसुः पपाताम्बसि कृत्तशीर्षो निकृत्तशृङ्गोद्धृरिवीन्द्रतेजसा तस्यात्मजा सप्तपितुर्वधातुराः प्रतिक्रियामर्षजुषः समुद्यताः ताम्रोऽन्तरिक्षश्रवणो विभावसुः वसुर्नभस्वानरुणश्च सप्तमः पीठं पुरस्कृत्य चमोपतिं हृदि भौमप्रयुक्तानि रगन्धृतायुधाः प्रायुञ्जता साध्य शरानसीन् गदाः शक्तिरुष्टिशूलान्यजितेरुषोल्बनाः तच्चस्त्रकूटं भगवान् स्वमार्गनैः अमोघवीर्यस्तिलशश्च कर्तः तान् पीठमुख्याननयद्यमक्षयं निकृत्तशीर्षोर्भुजाङ्घ्रिवर्मणः स्वानीकपानच्युतचक्रसायकैः तथा निरस्तान्नरकोद्धरासुतः निरीक्ष्य दुर्मर्शनाश्रवन्मदैः गजैः पयोधिप्रभवैर्निराक्रमत् दृष्ट्वा सभार्यं गरुडोपरि स्थितं सूर्योपरिष्टात् सतडिद्धनं यथा कृष्णं स तस्मै व्यसृजच्छदग्निं योधाश्च सर्वे युगपत्स्म विव्यधुः तद्भौमसैन्यं भगवान् गदाग्रजो विचित्रवाजैर्निशितैः शिलीमुखैः निकृत्तबाहोरुशिरोद्रविग्रहं चकार तर्ह्येव हताश्वकुञ्जरं यानि योधैः प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तान्यच्चिन तीक्ष्णैः
शरैर्यैकैकशस्त्रिभिः उह्यमानसुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्मता हन्यमानाः तुण्डपक्षनखैर्गजाः पुरमेवाविशन्नार्ता नरको युध्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्दितं स्वकं तं भौमप्राहरच्छक्त्या वज्रः प्रतिहतो यतः नाकम्पततया विद्धो मालाहत इव द्विपः शूलं भौमोच्युतं हन्तुम् आदधे विततोद्यमः तद्विसर्गात् पूर्वमेव नरकस्य शिरो हरिः अपाहरद्गजस्तस्य चक्रेण क्षुरनेमिना सकुण्डलं चारुकिरीटभूषणं बभौ पृथिव्यां पतितं समुज्ज्वलत् हाहेति साद्विदृशयः सुरेश्वरा माल्यैर्मुकुन्दं विकिरन्तईडिरे ततश्च भूः कृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनतरत्नभास्वरे स वै जयन्त्यावनमालयार्पयत् प्राचेतसं छत्रमतो महामनिम् अस्तौषीदत विश्वेशं देवी देववरार्चितं प्राञ्जलिः प्रणता राजन् भक्तिप्रणवया धिया भूमिरुवाच नमस्ते देवदेवेश शङ्खचक्रगदाधर भक्तेच्छोपातरूपाय परमात्मन्नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजाय जनयित्रेस्य ब्रह्मणेऽनन्तशक्तये परावरात्मन् भूतात्मन् परमात्मन् नमोऽस्तु ते त्वं वै सिसृक्षूरज उत्कटं प्रभो तमो निरोधाय बिभर्ष्य संवृतः स्थानाय सत्वं जगतो जगत्पति कालः प्रधानं पुरुषो भवान् परः अहं पयो ज्योतिरतानिलो नभो मात्राणि देवा मन इन्द्रियाणि कर्ता महानित्यखिलं चराचरं त्वयि यद्वितीये भगवन्नयं भ्रमः तस्यात्मजोऽयं तव पादपङ्कजं भीतः प्रपन्नार्तिहरोपसाधितः तत्पालयेनं कुरु हस्तपङ्कजं शिरस्य मुष्या किल कल्मषापहम् श्रीशुक उवाच इति भूम्यार्तितो वाग्भिः भगवान् भक्तिनम्रया दत्त्वा भयं भौमगृहं प्राविशत् सकलर्धिमत् तत्र राजन्यकन्यानां 6,000,000 भौमाहृतानां विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरं विमोहिताः मनसा वव्रिरे भीष्टं पतिं दैवोपसादितं भूयात् पतिरयं मह्यं दाता तदनुमोदताम् इति सर्वाः पृथक् कृष्णी भावेन हृदयं दधुः ताः प्राहिनोद्वारवतीं सुमृष्टविरजोऽम्भराः नरयानैर्महाकोशान् रथाश्वान् द्रविणं महत् ऐरावतकुलेबांश्च चतुर्दन्तांस्तरस्विनः पाण्डुरांश्च 64 प्रेषयामास केशवः गत्वा सुरेन्द्रभवनं दत्त्वादित्यै च कुण्डले पूजितस्त्रिदशेन्द्रेण सहेन्द्राण्या च सप्रियः चोदितो भार्ययोत्पाट्य
पारिजातं गरुत्मती आरोप्य सेन्द्रान् विबुधान् निर्जित्योपानयत्पुरं स्थापितः सत्यभामाया गृहोद्यानोपशोभनः अन्वगुर्भ्रमरा स्वर्गात् तद्गन्धासवलं पटाः यया चानम्य किरीटकोटिभिः पादौ स्पृशन्नच्युतमर्थसाधनं सिद्धार्थये तेन विगृह्यते महान् अहोसुराणां च तमोद्दिगाढ्यताम् अतो मुहूर्त एकस्मिन् नानाघारेषु तास्त्रियः यतोपये मे भगवान् स्तावद्रूपधरो व्ययः गृहेषु तासामनपायतर्क्यकृते निरस्तसाम्यातिशयेष्वस्थितः रेमे रमाभिर्निजकामसम्प्लुतो यतेतरो गार्हकमेदिकांश्चरन् इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यधीयां बेजुर्मुदा विरतमेधितयानुराग हासावलोकानवसङ्गमजल्पलज्जाः प्रद्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमणवीजनगन्धमाल्यैः केशप्रसारशयन स्नपनोपहार्यैः दासीशतापि विभोर्विदधुस्म दास्यम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरण नरकवतो नाम एकोनषष्टितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ षष्टितमोऽध्यायः। श्रीशुक उवाच कर्हिचित् सुखमासीनं स्वतल्पस्तं जगद्गुरुं पतिं पर्यचरद्भैष्मी व्यजनेन सखीजनैः यस्त्वेतल्लीलया विश्वं सृजत्यद्यवतीश्वरः स हि जातस्वसेतूनां गोपीताय यदुष्वजः तस्मिन्नन्तर्गृहे भ्राजन् मुक्ताधाम विलम्बिना विराजिते वितानेन दीपैर्मणिमयैरपि मल्लिकाधामभिः पुष्पैः द्विरेपकुलनादितैः जालरन्ध्रप्रविष्टैश्च गोपीश्चन्द्रमसोमलैः पारिजातवनामोद वायुनोद्यानशालिना धूपैरगुरुजैराजन् जालरन्ध्रविनिर्गतैः पयः पेननिभे शुभ्रे पर्यङ्के कशिपूतमे उपतस्ते सुखासीनं जगतां ईश्वरं पतिं वालव्यजनमादाय रत्नदण्डं सखीकरात् तेन विजयति देवी उपासाञ्चक्र ईश्वरं सोपाच्युतं क्वनयति मणिनूपुराभ्यां रेजेङ्गुलीयवलयव्यजनाग्रहस्था वस्त्रान्तकूडकुचकुङ्कुमशोणहार भासानितम्बधृतया च पराग्य काञ्च्यां तां रूपिणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीतस्मयन्नलककुण्डलनिष्ककण्ठ वक्त्रोल्लसस्मितसुधां हरिराबभाषे। श्री भगवानुवाच राजपुत्रीप्सिता भूपैः लोकपालविभूतिभिः महानुभावैः श्रीमद्भिः रूपौदार्यबलोर्जितैः तान् प्राप्तान् अर्तिनो हित्वा
चैद्याद्धीन् स्मर दुर्मदान् दत्ता भ्रात्रा स्वपित्रा च कस्मानो ववृषे समान् राजभ्यो बिभ्यतः सुब्रूः समुद्रं शरणं गतान् बलवद्विकृतद्वेषान् प्रायस्त्यक्तनृपासनान् अस्पष्टवर्त्मनां पुंसाम् अलोकपतमीयुषाम् आस्थिताः पदवीं सुब्रूः प्रायसीदन्ति योषितः निष्किञ्चना वयं शश्वते निष्किञ्चन जनप्रियः तस्मात् प्रायेण न ह्याढ्या मां भजन्ति सुमध्यमे ययोरात्मसमं वित्तं जन्मैश्वर्या कृतिर्भवः तयोर्विवाहो मैत्री च नोत्तमादमयोः क्वचित् वैदर्भ्ये तथा विज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैर्हीना भिक्षुभिः श्लाघिता मुधाम् अतात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभं येन त्वमाशिषः सत्या इहामुत्र च लप्स्यसे चैद्यशाल्वजरासन्ध दन्तवक्त्रादयो नृपाः मम द्विषन्ति वामोरु रुक्मी चापि तवाग्रजः तेषां वीर्यमदान्धानां दृप्तानां स्मयनोत्तये आनीतासि मया भद्रे तेजोपहरता सताम् उदासीना वयं नूनं न स्त्रयपत्यार्तकामुकाः आत्मलब्ध्या स्महे पूर्णा गेहयोर्ज्योतिरक्रियाः श्रीशुक उवाच एतावद्उक्त्वा भगवान् आत्मानं वल्लभाम् इव मन्यमानामविश्लेषात् तद्दर्पघ्न उपारमत् इति त्रिलोकेशपतेस्तदात्मनः प्रियस्य देव्यश्रुतपूर्वमप्रियम् आश्रुत्य भीता हृदि जातवेपतुः चिन्तां दुरन्तां रुदति जगामः पदासु जातेन न कारुणश्रिया भुवं लिकन्त्यश्रुभिरञ्जनासितैः आसिञ्चति कुङ्कुमरूषितौ स्तनौ तस्तावधूमुख्यातिदुःखरुद्धवाक् तस्यासु दुःखभयशोकविनष्टबुद्धेः हस्ताच्छ्लत्तद्वलयतो व्यजनं पपात देहश्च विक्लवधियः सहसैव मुह्यन् रम्भेव वायुविगता प्रविकीर्य केशान् तद्दृष्ट्वा भगवान् कृष्णः प्रियायाः प्रेमबन्धनं हास्यप्रौढिमजानत्याः करुणः सोन्वकम्पत पर्यङ्कादवरुह्याशु ताम् उद्धाप्य चतुर्भुजः केशान् समूह्य तद्वक्त्रं प्रामृजत्पद्मपाणिना प्रमृज्याश्रुकले नेत्रे स्तनौ चोपहतौ शुचा आश्लिष्य बाहुना राजन् अनन्यविषयां सतीं सान्त्वयामास सान्त्वज्ञः कृपया कृपणां प्रभुः हास्यप्रौढिभ्रमच्चित्ताम् अतदर्हां सतां गतिः श्रीभगवानुवाच मा वैदर्भ्यसूयेताम् जाने त्वां मत्परायणां त्वद्वच श्रोतुकामेन क्ष्वेल्याचरितमङ्गने मुखं च प्रेम संरम्भ स्फुरिताधरमीक्षितुं कटाक्षे पारुणापाङ्गं सुन्दरभ्रुकुटीतटम् अयं हि परमो लाभो गृहेषु गृहमेधिनां यन्नर्मैर्नीयते यामः प्रियया भीरुभामिनी श्रीशुक उवाच सैवं भगवता राजन् वैदर्भी परिसान्त्विता ज्ञात्वा तत्परिहासोक्तिं प्रियत्यागभयं जगौ बभाष ऋषभं पुंसां वीक्षन्ति भगवन्मुखं सौरीडहासरुचिर
स्निग्धापाङ्गेन भारत। रुक्मिण्युवाच नन्वेवं एतदरविन्दविलोचनाः यद्वै भवान् भगवतो सदृशी विभूम्नः क्व स्वे महिम्न्यभिरतो भगवान् स्त्रयदीशः क्वाहं गुणप्रकृतिरज्ञगृहीतपादा सत्यं भयादिव गुणेभ्य उरुक्रमान्तः शेते समुद्र उपलम्भनमात्रात्मा नित्यं गतीन्द्रियगणैकृतविग्रहस्त्वं त्वत्सेवकैर्नृपपदं विदुतं तमोन्धं त्वत्पादपद्ममकरन्दजुषामुनीनां वर्त्मास्फुटं नृपशुभिर्ननु दुर्विभाव्यं यस्मादलौकिकमिवेहितम् ईश्वरस्य भूमन्स्तवेहितमतो अनुये भवन्तं निष्किञ्चनो ननु भवान्न यतोऽस्ति किञ्चिद् यस्मै बलिं बलिभुजोऽपि हरन्त्यजाध्याः न त्वा विदन्त्यसुतृपोऽन्तकमाढ्यतान्धाः प्रेष्टो भवान् बलिभुजामपि तेऽपि तुभ्यं त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाञ्छया सुमतयो विसृजन्ति कृत्स्नं तेषां विभो समुचितो भवतः समाजः पुंसस्त्रियाश्चरतयो सुखदुःखिनोर्न त्वं यस्तदण्डमुनिभिर्गदितानुभाव आत्मात्मदश्च जगताम् इति मे वृतोऽसि हित्वा भवद्भ्रुव उदीरितकालवेग ध्वस्ताशिशोऽब्जभवनाकपतिं कुतोऽन्ये जाढ्यं वचस्तव गदाग्रजयस्तु भूपान् विद्राव्य शार्ङ्गनिनधेन जगर्तमां त्वं सिंहो यथा स्वबलिं ईश पशून् स्वभागं तेभ्यो भयाद्यदुदधिं शरणं प्रपन्नः यद्वाञ्छया नृपशिखामनयोऽङ्गवैन्य जायन्त नागुषगयादयद् ऐक्यपत्यं राज्यं विसृज्य विविशूर्वणमम्बुजाक्ष सीदन्ति तेऽनुपदवीं तैहास्तिताः किम् कान्यं श्रयेत तव पादसरोजगन्धम् आग्राह्य सन्मुखरितं जनतापवर्गं लक्ष्म्यालयं त्वविगणय्य गुणालयस्य मर्त्या सतोरुभयमर्थविविक्तदृष्टिः तं त्वानुरूपमभजं जगतामधीशम् आत्मानमत्र च परत्र च कामपूरम् स्यान्मे तवाङ्घ्रिररणं श्रुतिभिर्भ्रमन्त्या यो वै भजन्तमुपयाज्ञनृतापवर्गः तस्यास्युरच्युतनृपा भवतोपतिष्ठाः स्त्रीणां गृहेषु करगोष्वबिडालभृत्याः यत्कर्णमूलमरिकर्षणनोपयायाद् युष्मत्कथामृडविरिञ्च सभासु गीतां त्वग्श्मश्रुरोमनककेशभिनद्धमन्तः मांसास्ति रक्तकृमिभिट्कपभित्तवादं जीवच्छवं भजति कान्तमतिर्विमूढा या ते पदाब्जमकरन्दमजिघ्रति स्त्री अस्त्वम्बुजाक्ष मम ते चरणानुराग आत्मन् रतस्य मयि चानतिरिक्तदृष्टेः यर्ह्यस्य वृद्धय उपात्तरज्योतिमात्रो मां ईक्षसे तदुहनः परमानुकम्पा नैवालीकमहं मन्ये वचस्ते मधुसूदन अम्बाया इव हि प्रायः कन्याया स्याद् रतिः क्वचित् रूढायाश्चापि पुंश्चल्या मनोज्ञेति नवं नवं बुधो सतिं न बिब्रूयात् तां बिभ्रदुभयच्युतः। श्रीभगवानुवाच साध्व्येतच्छ्रोतुकामैः त्वं राजपुत्री प्रलम्बितां मयोदितं यदन्वात सर्वं तत्सत्यमेव हि
यान् यान् कामयसे कामान् मय्यकामाय भामिनि सन्ति ह्येकान्तभक्तायाः तव कल्याणि नित्यधा उपलब्धं पतिप्रेम पातिव्रत्यं च ते नघे यद्वाक्यैश्चाल्यमानाया न धीर्मय्यपकर्षिता ये मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया कामात्मानोपवर्गेशं मोहिता मम मायया मां प्राप्य मानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पदयेव तत्पतिं ते मन्दभाग्या निरयेऽपि ये नृणां मात्रात्मकत्वात् निरयस्सु सङ्गमः दिष्ट्या गृहेश्वर्यसकृन्मयि त्वया कृतानुवृत्तिर्भवमोचनी कलैः सुदुष्करासौ सुतरां दुराशिषो यसुम्भराया निकृतिञ्जुषस्त्रियाः न त्वादृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिनि यया स्वविवाहकाले प्राप्तान् नृपाणवगणय्य रघोहरोमि प्रस्थापितो द्विज उपश्रुतत्सत्कतस्य भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाहपर्वणि च तद्वदमक्षगोष्ठ्यां दुःखं समुत्तमसहोस्मदयोगभीत्या नैवाब्रवीः किमपि तेन वयं जितास्ते दूतस्वयात्मलभेन सुविविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिहास इदमङ्गमनन्ययोग्यं तिष्ठेत तत्त्वयि वयं प्रतिनन्दयामः। श्रीशुक उवाच एवं सौरतसंलापैः भगवान् जगदीश्वरः स्वरतो रमया रेमि नरलोकं विडम्बयन् ततान्यासामपि विभुः गृहेषु गृहवानिव आस्थितो गृहमेधीयान् धर्मान् लोकगुरुर्हरिः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणीसंवादो नाम षष्ठितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकषष्टितमोऽध्यायः। श्रीशुक उवाच एकैकशस्ताः कृष्णस्य पुत्रान् दशदशाबलाः अजीजननवमान् पितुः सर्वात्मसम्पदां गृहादनपगं वीक्ष्य राजपुत्र्योच्युतं स्थितं प्रेष्टं नियमं सतस्वं स्वं न तत्तत्त्वविदस्त्रियः सार्वब्जकोशवदनायत बाहुनेत्र सप्रेमहासरसवीक्षितवल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वैर्विभ्रमैः समशकन्वनिता विभूनः स्मायावलोकलवदर्शितभावहारी भ्रूमण्डल प्रहितसौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैः यस्येन्द्रियं विमतितुं करणैर्न शेकुः इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयां बेजुर्मुदा विरतमेधितयानुराग आसावलोकनवसङ्गमलालसाद्यम् प्रत्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमणवीजनगन्धमाल्यैः केशप्रसारशयनस्नपनोपहार्यैः दासीशतापि विभोर्विदधुस्म दास्यम्
तासां या दशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टौ महिष्यस्तत्पुत्रान् प्रद्युम्नादीन् गृह्णामि ते चारुदेष्णसुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुश्चारुगुप्तश्च भद्रचारुस्तथा परः चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः प्रद्युम्न प्रमुखा जाता रुक्मिण्यां नावमाः पितुः भानु सुभानु स्वर्भानुः प्रभानुर्भानुमांस्तताः चन्द्रभानुर्बृहद्भानुः अतिभानुस्तथाष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामात्मजा दश साम्बः सुमित्रः पुरजित् शतजिच्च सहस्रजित् विजयश्चित्रकेतुश्च वसुमान् द्रविडः क्रतुः जाम्बवद्भ्या सुता हि एते साम्बाभ्याः पितृसम्मताः वीरश्चन्द्रोश्वसेनश्च चित्रगुर्वेगवान् वृषः आमः शङ्कुर्वसु श्रीमान् कुन्तेर्नाग्नजिते सुताः श्रुतः कविर्वृषो वीरः सुबाहुर्भद्रये कलः शान्तिर्दर्शः पूर्णमासः कालिन्द्या सोमको वरः प्रघोषो गात्रवान् सिंहो बलः प्रबल ऊर्ध्वकः माध्र्याः पुत्रा महाशक्तिः सगवोजोपराजितः वृको हर्षो नीलो वृद्रो वर्धनोन्नाद एव च महाशपावनो वह्निः मित्रविन्दात्मजाः क्षुदिः सङ्ग्रामजिद्बृहत्सेनः शूरः प्रहरणोरिजित् जय सुभद्रो भद्राया वामायुश्च सत्यकः दीप्तिमांस्ताम्रतप्ताढ्या रोहिण्यास्तनया हरेः प्रद्युम्नाचानिरुद्धोऽभूत् रुक्मवद्यां महाबलः पुत्र्यां तु रुक्मिणो राजन् नाम्ना भोजकटेपुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णजातानां सहस्राणि च षोडशः राजोवाच कथं रुक्म्यरिपुत्राय प्रादाद्दुहितरं युधि कृष्णेन परिभूतस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाज्ञाहि मे विद्वन् द्विषोर्वैवाहिकं मितः अनागतमतीतं च वर्तमानम् अतीन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः श्रीशुक उवाच वृत्तस्वयंवरे साक्षाद् अनङ्गोऽङ्गयुतस्तया राज्ञः समेतान् निर्जित्य जगारे करतो युधि यद्यप्यनुस्मरन् वैरं रुक्मी कृष्णावमानितः व्यतरद्भागिनेयाय सुतां कुर्वन् स्वसुः प्रियं रुक्मिण्यास्तनयां राजन् कृतवर्मसुतो बली उपयेमे विशालाक्षीं कन्यां चारुमतिं किल दौहित्रायानिरुद्धाय पौत्रीं रुक्म्य ददात् हरेः रोचनां बद्धवैरोपि स्वसुः प्रियचिकीर्षया जानन्न धर्मं तद्यौनं स्नेहपाशानुबन्धनः तस्मिन्नभ्युदये राजन् रुक्मिणी रामकेशवौ पुरं भोजकटं जग्मुः साम्बप्रद्युम्नकादयः तस्मिन्निवृत्त उद्वाहे कालिङ्गप्रमुखा नृपाः तृप्तास्ते रुक्मिणं प्रोचुः बलमैक्षर्विनिर्जय अनक्षज्ञो ह्ययं राजन् अपि तद्व्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षैरुक्म्यधीव्यत
शतं सहस्रमयुतं रामस्तत्रादधेपणं तं तु रुक्म्यजयत्तत्र कालिङ्गः प्राहसद्बलं दन्तान् सन्दर्शयन् उच्चैः नामृष्यत्तद्हलायुधः ततो लक्षं रुक्म्यगृह्णाथ ग्लगं तत्राजयद्बलः जितवानहमित्याह रुक्मीकैतवमाश्रितः मन्युनाक्षुभितः श्रीमान् समुद्र इव पर्वणि जात्यारुणाक्षोतिरुषा न्यर्बुदं ग्लहमादधे तं चापि जितवान् रामो धर्मेण चलमाश्रितः रुक्मी जितं मया त्रीमि वदन्तु प्राश्निका इति तदा ब्रवीन्नभोवानि बलेनैव जितो ग्लगः धर्मतो वचनेनैव रुक्मी वदति वै मृषां तामनादृत्य वै दर्भो दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायोऽयं गोपालावनगोचराः अक्षैर्दीव्यन्ति राजानो बाणैश्च न भवादृशाः रुक्मिणैवमधिक्षिप्तो राजभिश्चोपहासितः क्रुद्धः परिगमुद्यम्य जग्ने तं नृम्न संसदि कलिङ्गराजं तरसा गृहीत्वा दशमे पदे दन्तानपातयत् क्रुद्धो योगसद्विवृतैर्द्विजैः अन्ये निर्भिन्नबाहुरो शिरसो रुधिरोक्षिताः राजानो दुद्रुहुर्भीता बलेन परिगार्तिताः निहते रुक्मिणीश्याले नाब्रवीत् साध्वसाधु वा रुक्मिणी बलयो राजन् स्नेहभङ्गभयाद् हरिः ततो अनिरुद्धं सह सूर्ययावरं रथं समारोप्य ययुः कुशस्थलीं रामादयो भोजकटाद् दशार्हाः सिद्धा किलार्ता मधुसूदनाश्रयाः। ॐ श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मीवधो नाम एकषष्टितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।